आकारात् पुल्लिंग, इकारात् पुल्लिंग, उकारात् पुल्लिंग शब्दाः। भवतां समेषामपि हार्दं हार्दं स्वागतमस्ति। गतदिवसे अकारान्त पुल्लिङ्गस्य रूपाणि, इकारान्तस्य उकारान्तस्य रूपाणि वयं पठितवन्तः। इतोपि धातु रूपेषु किं किं दृष्टवन्तः स्मरणे अस्ति? धातु रूपे किं पठितवन्तः? धातु रूप लट् लकार महोदय, लट् लकार आत्मनेपदी। लट्लकारः आत्मनेपदी। अस्तु, अद्य वयम् आत्मनेपदी धातूनामेव रूपाणि पठिष्यामः, किन्तु लोट् लकारस्य वयं रूपाणि पठिष्यामः। लोट् लकारे किं भवति? तत्र आज्ञार्थक कम भवति, किन्तु प्रश्नः अयमस्ति, यत्र आज्ञा न भविष्यति तत्र किं कुर्मः? यत्र आज्ञा नास्ति तत्र वयम्, आज्ञा नास्ति इत्युक्ते अनुरोधः, यदि कश्चित् ज्येष्ठः अस्ति तर्हि तम् अथवा तां वयम् आज्ञां दातुं न शक्नुमः। तदर्थं तत्र का आवश्यकता भवति? अनुनयस्य, अनुरोधस्य आवश्यकता भवति। तदा वयं तस्मै अनुरोधं कुर्मः। अतः तत्र आज्ञार्थे अथवा अनुनयार्थे, आज्ञा लिखिता अस्ति मूलरूपेण, किन्तु ज्येष्ठाः भवन्ति, गुरवः भवन्ति, तर्हि तेषां कृते वयं आज्ञां दातुं न शक्नुमः। तर्हि तदर्थम् अनुनयः, अनुरोधः इत्यपि भवति। अधुना वयं लोटलकारस्य रूपाणि पठिष्यामः। लोट्लकारस्य रूपाणि पठिष्यामः। भाषधातोः, भाषधातोः रूपाणि कथं चलन्ति इति वयं पश्यामः। अधुना अत्र भाषधातुः अस्ति। भवन्तः तत्र एकवारम् अहम् उच्चारयामि, अनेन आधारेण अत्र भविष्यति। तर्हि तेन आधारेण भवन्तः तत्र द्रष्टुं शक्नुवन्ति। यथा लोट् लकारः भाषधातुः, भवान् भाषतां, भवन्तौ भाषेतां, भवन्तः भाषन्तां, त्वं भाषस्व, युवां भाषेतां, यूयं भाषध्वम्, अहं भाषै, आवां भाषावहै, वयं भाषामहे। अनेन आधारेण वयम् अत्र दृष्टवन्तः यत् अत्र कथं प्रयोगः तत्र भवति। अग्रे अहम् अग्रिमा धातुः अस्ति, अग्रे चलामि। इदानीं भवन्तः अस्य अभ्यासं करिष्यन्ति। राजधातुः अस्ति, राजधातोः रूपाणि वदिष्यति शिक्षा नायक। भवान् राजतां, भवन्तौ राजेतां, भवन्तः राजन्तां, त्वं राजस्व, युवां राजेथां, यूयं राजध्वम्, अहं राजै, आवां राजावहै, वयं राजामहै। सम्यक्। अग्रे अस्ति विदधातुः। विदसत्तायाम् एका धातुः भवति विदज्ञाने, अत्र अस्ति विदसत्तायाम्। तर्हि अस्याः धातोः रूपाणि वदिष्यति गौरव महोदय। भवान् विद्यतां, भवन्तौ विद्यतां, भवन्ता विद्यन्तां, त्वं विदस्व, त्वां विद्येतां, यूयं विद्युत्तम्, अहं विद्ये, अवां विद्यावहे, वयं विद्यामहे। सम्यक्। अग्रे वदिष्यति विजया कुमारी महोदय, रम धातुः। विजया महोदय। ओके ओके। भवान् रमता,
भवन्तौ रमेता भवन्तः रमन्ता त्वं रमस्व युवा रमेतां यूयं रमध्वम् अहं रमे आवां रमावहै वयं रमामहै। सम्यक् समीचीनं। सीमा महोदय अग्रे वदिष्यति म्री धातुः। वृद्धः म्रियतां वृद्धौ म्रियेतां वृद्धाः म्रियन्तां त्वं म्रियस्व वा म्रियेथां यूयं म्रियध्व अहं म्रिये आवां मृजामहे वयं मृजामहे। अग्रे चलामः। अग्रे अस्ति कामय धातुः। कामय धातुः दीपक महोदय। कामयतां भवन्तौ कामयेतां भवन्तः कामयन्तां त्वं कामयस्व वा कामयेतां त्वं कामयध्व अहं कामयै आवां कामयावहि वयं कामयामहे। अस्तु। अग्रे गौरव महोदय वृद्धधातुः। भवान् वर्धतां भवन्तो वर्धतां भवन्ता वर्धन्तां। पुनः उच्चारणं सम्यक् करोतु। भवान् वर्धतां भवन्तो वर्धेतां भवन्ता वर्धन्तां त्वं दस्सु वा वर्धेतां यूयं वर्धेत्यम् अहं वर्धे आवां वर्धावहे वयं वर्धामहे। अग्रे सुधीर महोदय धातुः। सुधीर महोदय सुजीत महोदय क्षम्यतां सुजीत महोदय सुजीत मिश्र महोदय। सुजीत महोदय न वदिष्यति। आनंद कुमारी कैप्टन महोदय भवती वदतु। राम महोदय शुभदातु लोट्लकारः भवान् शोभतां शोभतां भवन्तौ शोभेतां भवन्तः शोभन्तां त्वं शोभस्व युवां शोभेयां यूयं शोभत्वम् अहं शोभै आवां शोभावहै वयं शोभामहे। धन्यवाद महोदय। अग्रे अनुष्ठे महोदय भवान् एतां गुहेरन् त्वं गुहस्व युवा गुहयथां गुहध्वम् अहं गुहे आवां गुहामहे वयं गुहामहे। अस्तु। अग्रे वयम् अद्य अजन्त स्त्रीलिंग रूपाणां विषये ज्ञास्यामः। अजन्त स्त्रीलिंग इत्युक्ते अत्र पश्यन्तु अजन्त स्त्रीलिंग पदानि कानि। अच येषाम् अन्ते सन्ति तादृशाः स्त्रीलिंग शब्दाः। अत्र पश्यामस्तदा अहं स्क्रीन् एव शेर् करोमि। किमर्थमत्र किञ्चित् विस्तारः महोदय। किम् स्क्रीन् लघु अस्ति किञ्चित् विस्तारः तदर्थमेव इदानीं विस्तारः भविष्यति चिन्ता मास्तु।
अधुना दृश्यते खलु? हाँ, तर्हि अजन्त स्त्रीलिङ्गशब्दाः अच येषां सन्ति अच इत्युक्ते स्वराः येषाम् अन्ते सन्ति तादृशाः स्त्रीलिङ्गे ये शब्दाः सन्ति अजन्त स्त्रीलिङ्गशब्दाः भवन्ति। मुख्यरूपेण यदि पश्यामः तदा अत्र आकारान्तम् ईकारान्तं द्वयोः पद नाम पदयोः अथवा वर्णयोः अन्ते ये सन्ति तादृशाः शब्दाः अधिकाधिकाः भवन्ति। 90% इति वदामः चेत् सम्यक् अस्ति। नाम बालिका, रमा, राधा, सीता, गीता, मीता इत्यादिकं न। स्त्रीलिङ्गे पश्यामः तदा ईकारान्ते स्त्रीलिङ्गे अपि तथैव अधिकानि सन्ति यथा पार्वती, नदी, देवी, घटी, सूची। अत्र नाम पश्यामः चेत् आकारान्त इकारान्तेषु अत्रैव अधिकाधिकाः सन्ति। अनुष्ठा, आनन्दकुमारी, सीमा, विजयाकुमारी, शिक्षा, यशोदा प्रायः आकारान्ते अथवा ईकारान्ते एव सन्ति। तर्हि अत्र अनन्तरम् एवं नास्ति यत् केवलम् आकारान्ते इकारान्ते एव भवन्ति। उक्तवान् यत् अत्र इकारान्ते, उकारान्ते, ऋकारान्ते इत्यादिषु अपि भवन्ति, किन्तु तेषां संख्या न्यूना भवति। तर्हि यथा मति अस्ति न, मति इकारान्तं पदम् अस्ति न, कटि अस्ति इकारान्तं पदं, मातृ इति ऋकारान्तं पदं, दुहितृ इति ऋकारान्तं पदं, विधि इति इकारान्तं पदं। तत्र तु हलन्तशब्देषु न गच्छामः इदानीं। अस्तु, एवम् अत्र शब्दाः दत्ताः। यथात्र पश्यामः तदा बालिका, सीता, श्यामा आकारान्ते स्त्रीलिङ्गं, धेनु, तनु उकारान्तं, देवी, लेखनी, वेल्लनी ईकारान्तं, मातृ, दुहितृ न, एते शब्दाः एतौ द्वौ अपि द्वेपि पदे स्त्रीलिङ्गे, ऋकारान्ते स्त्रीलिङ्गे। इदानीम् अजन्ते स्त्रीलिङ्गशब्दानां प्रथमा विभक्तौ त्रिषु वचनेषु वाक्यप्रयोगः कथं भवति इति वयं पश्यामः। यथा बालिका गच्छति, सीता लिखति, श्यामा पठति। अत्र आकारान्ते अस्ति, अग्रे वयं केवलं धातूनां योजनं कृतवन्तः। तथैव यदि कर्म त्रिषु वाक्येषु अत्र नास्ति, अग्रे अस्ति कर्मापि। धेनुः दुग्धं ददाति, दा धातुः न, कस्मै ददाति तदा चतुर्थी भविष्यति, यः स्वीकरोति न, दोहनकर्ता यः अस्ति। तो धेनुः दुग्धम् इति कर्म अस्ति, धेनुः इति कर्ता, ददाति इति क्रिया। धेनुः दुग्धं ददाति। तर्हि अत्र धेनुः इति इकारान्तं पदं वयं किं पठन्तः स्मः? अत्र अजन्त शब्दं कस्मिन् लिङ्गे? स्त्रीलिङ्गे। तदपि यदि विस्मरन्तु तदा अजन्तस्य अपेक्षया अत्र पूर्वं किं पठितवन्तः? सुबन्तं तिङन्तं। तर्हि अत्र किमस्ति? सुबन्तम् अस्ति अथवा तिङन्तम् अस्ति? सुबन्तम्। शब्दरूपे अत्र सुबन्तं, सुबन्तरूपाणि अत्र सन्ति। अद्य संख्या न्यूना अस्ति, न जाने किमर्थं। जनाः शयनं कुर्वन्तः भवन्ति अथवा कुत्र भवन्ति, संख्यां दृष्ट्वा अथवा मम पाठने एव दोषः स्यात् कदाचित्। भवान् सम्यक् महोदय सम्यक् पाठयति। अग्रिमे मासे अहं चिन्तयन्नस्मि पुनः प्रथमस्तरमेव पाठयामि। द्वितीयस्तरे तथा तावत् आनन्दः अपि नागच्छति, मम पाठने न तु भवतां पठने। तर्हि अग्रिमे मासे प्रथमस्तरस्य कक्षा भविष्यति। द्वितीयं संस्थानस्य इयं योजना चलति, भवन्तः अन्येभ्यः सर्वेभ्यः सूचयन्तु। नवीनः कश्चित् भवतां दायित्वं न्यूनातिन्यूनम् अस्मिन् वारे कस्यापि एकस्य योजनं कुर्वन्तु। श्वः यथा समयं कक्षां कुर्यात्, आवश्यकं नास्ति यत् ममेव कक्षायां पठेत् न। आदिनं कक्षाः चलन्ति, अन्यस्यां कक्षायामपि गत्वा पठितुं शक्नोति, किन्तु भवतां दायित्वं स्यात् यत् एकस्य छात्रस्य योजनम् अग्रिमे मासे भवेत्। किं भविष्यति वा न? महोदय अहं त्रयः छात्रं योजयितुं शक्नोमि। त्रीन् छात्रान्। तर्हि अत्र धेनुः दुग्धं ददाति, तनुः कृशा अस्ति। अत्र पश्यामः चेत्
यतोहि अत्र विशेषणं वदति कृशातनुः न तदपि कर्तुं शक्नुमः। तु अत्र उकारान्ते स्त्रीलिङ्गे देवी आशीर्वादं ददाति एषा मोहनस्य लेखनी तर्हि देवी लेखनी विल्लनी न इकारान्ते स्त्रीलिङ्गे माता दुहिता इत्यादिकं तत्र ऋकारान्त स्त्रीलिङ्गे भवति। तर्हि इदानीं भवन्तः एकवचने एवमेव पदानि स्वीकृत्य भवन्तः स्वस्य नामपि स्वीकृत्य वाक्यं वक्तुं शक्नुवन्ति। तर्हि कः आरम्भं कः करिष्यति? शिक्षे वदतु। माता माता स्थालिकायां पचति। माता स्थालिकायां पचति। अस्तु, सम्यक्, समीचीनं। यशोदा महोदय। नमो नमः महोदय। यशोदा कृष्णबलराम किम्? यशोदा कृष्णबलराम पालयति। यशोदा कृष्णबलरामं पालयति। कृष्णबलरामौ। आम् बलरामौ आम्, इदानीं समीचीनं, सम्यक्, उत्तमं। गौरव महोदय। समानार्थी बलराम हाँ, कदाचित् मम श्रवणे दोषः, अहं भवत्याः दोषं न वदामि। हाँ, उत्तमं। सीमा महोदय। श्यामा विद्यालयं पठति। श्यामा विद्यालयं पठति। विद्यालयं गत्वा पठति न? अस्तु। सीमा महोदय, भवती न उक्तवती। छात्रः विद्यालयं छात्रः विद्यालयं गच्छति। गच्छति। यत्र छात्रः इति पुल्लिङ्गे, स्त्रीलिङ्गे कथं? छात्रा न? शिष्या, हाँ, बालिका, बाला, अथवा नाम स्वीकरोतु कस्यापि। आम्। सीमा नगरे तिष्ठति। सीमा महोदया नगरे तिष्ठति न? अस्तु, दीपक आम्। महोदय। सीता दशरथस्य वधू आसीत्। सीता दशरथस्य वधू आसीत्। वधू। आसीत्। अस्तु, अनुष्ठे। हाँ, विजया आम् महोदय। महोदय। माता चायं ददाति। माता चायं ददाति। अस्तु, स्वीकरोतु, पिबतु तर्हि। विजया महोदय। किम्? किं महोदय? तत्र दशरथस्य वधू आसीत् अस्ति खलु, तत्र पुत्रवधू योजनीयं वा वधू शक्यते वा? वधू एव पर्याप्तं। पर्याप्तं वा? आम्, वधू इत्यनेन शब्देन तत्र बोधः भवति। बहु अस्ति, पुत्रवधू अस्ति चेत् न, तत्र योजयन्ति चेत् समस्या नास्ति। अनेन इतोपि स्पष्टता भवति यत् पुत्र की पत्नी है न, बहु है, किसकी बहु है न? यतोहि तत्र भ्रातुः अपि पत्नी भवति। अनुजस्य यदि ज्येष्ठः अस्ति तदापि वधू इति वक्तुं शक्नुमः न, अथवा या कापि महिला वधू अस्ति न भवेत्, किन्तु पुत्रस्य वधू अस्ति चेत्, पत्नी अस्ति तदा पुत्रवधू वक्तुं शक्नुमः, अत्र समस्या नास्ति। किन्तु वधू इत्यपि पदं वदामः तदापि समस्या नास्ति न? हाँ, अग्रे आनंदकुमारी कैप्टन महोदय। आम् महोदय। मम मातामही हरिनामं जपति। हरिनाम जपति। हरि ओम्। आम् महोदय। हाँ, नमो नमः महोदय। आगमिष्यामि अहम्। यानं तु सपाद 9 वादने अस्ति। आम् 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 आम्, अब यथा यानं प्रापयिष्यति, मम तु भविष्यति एव, ससमयम् आगच्छामि। आम् आम्, अस्तु अस्तु अस्तु, नमो नमः। अहम् इतः प्रस्थानं कृत्वा सूचयिष्यामि।
अस्तु नमो। अद्य किमस्ति, अद्य द्वितीया पश्चिमीचम्पारण्यम् अस्ति, तत्र मम व्याख्यानमस्ति। प्रवासः, संस्कृतसप्ताहः चलति खलु, यतोहि प्रान्तस्य दायित्वमस्ति आं अत्र महोदय। बिहारप्रान्ते, अतः सूचना प्राप्ता मया, अतः उक्तवान् अस्तु आगमिष्यामि। हाँ, तर्हि इदानीं प्रायः एकवचने प्रयोगः जातः, द्विवचने वाक्यप्रयोगं कुर्मः। बालिका बालिके, बालिके बालिका गच्छति, बालिके गच्छतः, सीता लिखति, सीते लिखतः, श्यामा पठति, श्यामे पठतः, धेनुः धेनु, धेनु दुग्धं दत्तः, ददाति दत्तः ददति, एवं रूपाणि चलन्ति। तनुः तनु, तनवः, तर्हि तनु कृषे स्तः, अस्ति स्तः सन्ति, पठति पठतः पठन्ति, लिखति लिखतः लिखन्ति। तर्हि द्विवचने गच्छतः पठतः लिखतः खादतः दत्तः स्तः, न एवं प्रयोगं कुर्मः। एक निमेष, कश्चित् आगच्छति। तर्हि अत्र वयम् एवं प्रयोगं कुर्मः। क्रमशः अत्र आकारान्ते स्त्रीलिङ्गे, उकारान्ते, ईकारान्ते तथा च ऋकारान्ते सन्ति। यानि पदानि भवन्तः पठितवन्तः तानि एव पदानि अत्र दत्तानि सन्ति। एवम् अधिकृत्य भवन्तः एकम् एकं वाक्यं वदन्तु। कः वदिष्यति आरम्भे? अस्तु, सीमा महोदय। किम्? मम प्राङ्गणे लते आगतः। लते तत्र आगतः इति न समीचीनं भाति। किमस्ति तत्र वयं यदा क्तप्रत्ययस्य प्रयोगं कुर्मः तदा परिवर्तनं भवति खलु, न? तर्हि आगता, लता इति आगता स्त्रीलिङ्गानुसारं, द्विवचने अस्ति लते, अतः आगते। मम प्राङ्गणे लते आगते। सोनाली महोदय। लता की महोदय। लता इत्युक्ते नाम किमपि पुष्पस्य यद् भवति न, पुष्पलता किं वदामः आङ्ग्ले इदानीं, मनी प्लांट अस्ति न, हाँ, तादृशाः लते पादपाः, लता जो हाँ, जो फैलते हुए मतलब जाए, जिसमें पुष्पादि रहते हैं, वृक्षवत् न भवति, यत्र कुत्रापि भवितुं शक्नोति लता, न? नाम गृहस्य अन्तः अपि वृक्षेषु अपि गच्छन्ति। महोदय। ज्ञातवान् न? महोदय बेल, बेल। हाँ, बेल इति अपि वक्तुं शक्नुमः। सोनाली महोदय, भवती वदतु। राधिके आपणं गच्छतः। राधिके आपणं गच्छतः, सम्यक्। गौरव महोदय। श्यामे पुस्तकं पठता। श्यामे पुस्तकं पठतः। अच्छा, श्यामे पुस्तकमपि पठितुं तत्र तेषाम् इच्छा भवति चेत् पुस्तकं पठतः अथवा पुस्तके पठतः अथवा पुस्तकानि पठतः। दो लोग हैं, अब एक लोग भी श्यामा पुस्तकं पठति अथवा पुस्तके पठति अथवा पुस्तकानि पठति न, तत् कर्तुं शक्नुमः। कर्म मध्ये भेदः न भविष्यति। यद् द्विवचने अस्ति चेत् कर्म मध्येपि द्विवचनमेव स्यात् न, कथनस्य आशयः एवमस्ति। हाँ, आनंद कुमारी कैप्टन महोदय। महोदय, यातारौ मन्दिरं प्रति गच्छतः। यातारौ मन्दिरं प्रति गच्छतः। अद्य किम् अस्ति? अद्य 10 निमेषानन्तरं न, नाम 40 आरभ्य सुभाषितस्य क्रमः चलिष्यति। भवन्तः सुभाषितं श्रावयिष्यन्ति न? तर्हि अद्य सज्जतामपि कुर्वन्तु। द्वितीयं 16तमे दिनाङ्के, अत्र 13 अस्ति न, एका प्रतियोगिता भविष्यति। तत्र गीतप्रतियोगिता, भाषणप्रतियोगिता, श्लोकगानप्रतियोगिता अथवा एवं प्रतियोगिताः भविष्यन्ति। अहं सूचीं प्रेषयिष्यामि।
तस्मिन् दिवसे तत्र यथा प्रेरणासत्रं भवति तद्वदेव अस्मिन् मासे यतोहि संस्कृतसप्ताहः चलति तद्वदेव प्रतियोगिताः भविष्यन्ति भवत्सु कश्चित् यः विजेता भविष्यति तस्य चित्रादिकं स्वीकृत्य वयं प्रसारयिष्यामः एवं प्रकल्पः संस्थानात् अस्मिन् मासे अस्ति न तर्हि भवतां तस्मिन् विषये सज्जता स्यात् श्लोकस्य सज्जतां कुर्वन्तु गीतस्य तथा च भाषणस्य तथा च इतोपि किम् अवशिष्टं सुभाषितस्य श्लोकं सुभाषितं तु मन्ये तस्मिन्नेव आगच्छति हाँ तर्हि अग्रे चलामः बहुवचने वाक्यप्रयोगः कथं भवति न यथा बालिका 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 बालिकाः बालिकाः गच्छन्ति सीताः लिखन्ति श्यामाः पठन्ति छात्राः गायन्ति गायिकाः गायन्ति लेखिकाः लिखन्ति पाचिकाः पचन्ति एवं प्रकारेण वयं तत्र प्रयोगं कर्तुं शक्नुमः अत्र मुख्यं लक्ष्यं किम् अस्ति सुबन्तरूपाणि सुबन्तानि सुप्रत्ययाः ये सामन्ते सन्ति सुप्रत्ययेषु अपि स्त्रीलिङ्गे ये प्रत्ययाः सन्ति तादृशाः नाम शब्दाः सन्ति तेषामत्र वाचनमस्ति आकारान्त स्त्रीलिङ्गे ईकारान्त स्त्रीलिङ्गे उकारान्त स्त्रीलिङ्गे ऋकारान्त स्त्रीलिङ्गे तर्हि तत्र आकारान्ते ईकारान्ते समस्या नास्ति भवन्तः बहुवारं तत्र पठितवन्तः बालिकाः सीताः श्यामाः लेखिकाः गायिकाः पाचिकाः न तत्र लेखनी लेखन्यः देवी देव्यः घटी घट्यः दर्वी दर्व्यः वेल्लनी वेल्लन्यः समस्या कुत्र भवति इकारान्ते उकारान्ते न तर्हि इकारान्ते यथा पुल्लिङ्गे भवति गुरुः गुरुः गुरवः तथैव अत्रापि अस्ति धेनुः धेनुः धेनवः तनुः तनुः तनवः इकारान्तेऽपि तथैव न यथा तत्र मुनिः मुनिः मुनेः आसीत् अत्र भवति बुद्धिः बुद्धिः बुद्धयः मतिः मतिः मतयः एवं अत्र रूपाणि चलन्ति ऋकारान्त मध्ये आगच्छामः चेत् माता मातरौ मातरः दुहिता दुहितरौ दुहितरः तत्र सम्बन्धवाचकेषु अहम् उक्तवान् आसम् आकारान्तं न भवति न अन्यथा तत्र आकारान्तवत् तत्र द्विवचने तद्भवति अग्रे अत्र वयं दृष्टवन्तः मातरः चायं ददाति मुख्यं किम् अस्ति अत्र ददाति दत्तः ददति बहुवचने किं भवति ददति बहवः किं परीक्षायां बहुषु परीक्षायाम् अत्र आगच्छति न दा धातोः बहुवचनस्य रूपम् अस्ति बहवः किं कुर्वन्ति तत्र एकः विकल्पः भवति ददन्ति एकः भवति ददाति न तर्हि ददाति इति तु प्रथमपुरुषस्य एकवचने अस्ति ददति इति प्रथमपुरुषस्य बहुवचने तर्हि ददाति दत्तः ददति इति भविष्यति मातरः चायं ददति दुहितरः विद्यालयं गच्छन्ति अत्र एतानि पदानि सन्ति बहुवचने भवन्तः एकम् एकं वाक्यं वदन्तु तर्हि कः वदिष्यति यशोदा महोदय अस्तु अस्तु चिन्ता मास्तु वाणी श्रीदेवी महोदय भवती वदतु भवती कुतः आगतवती इति ह्यः न उक्तवती न तु संख्यां मम पार्श्वे प्रेषितवती अतः एकवारं भवती स्वस्य संख्यां नाम कुतः आगच्छति इति विवरणं तथा च दूरवाणी संख्या स्थानं दूरवाणी संख्या नाम इत्यादिकं भवती मम वाट्सएप मध्ये प्रेषयतु येन भवत्याः पञ्जीकरणं स्यात् इतोपि यदि समूहे नास्ति चेत् भवती समूहे आगच्छतु तदा पाठ्यसामग्रीं भवती प्राप्स्यति या यत् PDF अस्ति न अस्य भवती प्राप्स्यति अन्यथा एवमेव कर्तुम् इच्छति चेत् समस्या नास्ति महोदय नमस्कारः मम नाम वाणीश्रीदेवी अहम् आन्ध्रप्रदेशतः कृतमिच्छामि एतत् पाठं नवीना आगता अस्ति पाठः अहं शृणोमि अतः अस्तु
अस्तु भवती इदानीं शृणोतु समस्या नास्ति मनोज पाठक महोदय भवान् वदतु बहुवचने वाक्यप्रयोगं करोतु शिक्षानायकारम्भं करोतु अस्तु भवती बालिकाः हाँ मनोज महोदय वदतु बालिकाः गच्छन्ति हाँ, अत्र लिखितमस्ति किञ्चित् एव परिवर्तनं कुर्वन्तु न युवत्यः अथवा बालिका अस्ति चेत् बालाः बालाः कूर्दन्ति किञ्चित् एव परिवर्तनं करणीयं तत्र मस्तिष्कं योजयन्तु केवलं सन्ति छात्राः सन्ति अस्तु छात्राः छात्राः सन्ति लेखिकाः लिखन्ति शिक्षे भवती वदतु सख्यः वार्तालापं कुर्वन्ति सख्यः वार्तालापं कुर्वन्ति सोनाली महोदय छात्राः कोलाहलं कुर्वन्ति छात्राः कोलाहलं कुर्वन्ति कोलाहलः मास्तु न वदतु किञ्चित् यदा वयं कोलाहलं कुर्मः कोलाहलं नाम उच्चैः वदामः यत् उच्चैः भवन्तः पठन्तु पाठयन्तु न श्लोकानां पठनं कुर्वन्तु तदा कोलाहलः स्वयमेव समाप्तः भविष्यति न सर्वे ध्यानेन पठिष्यन्ति हाँ वदतु बालाः श्रीमद्भगवद्गीतां पठन्ति सम्यक् शोभनम् अग्रे मनोज महोदय अच्छा भवान् तु उक्तवान् वदतु यदि वक्तुम् इच्छति तदा गौरव महोदय मालाः लिखन्ति मालाः लिखन्ति अथवा मालाः जपन्ति जना न मातरः हसन्ति मातरः हसन्ति न एवं कार्यं करिष्यन्ति चेत् मातरः हसिष्यन्ति एव आनन्दकुमारी कैप्टन महोदय महोदय मातरः महाकुम्भे स्नानम् अकुर्वन् स्नानम् अकुर्वन् अस्तु पदसान्निध्यमात्रेण उपपदविभक्ति प्रवर्तते बिभेति भीतिः यस्मात् भवति तत्र पंचमी विभक्तेः प्रयोगः भवति बालकः सूच्याः बिभेति बालकः सूच्याः बिभेति गुरोः अधीते शिष्यः गुरोः अधीते अस्य उदाहरणमस्ति प्रसिद्धम् उदाहरणमस्ति संस्कृतव्याकरणे उपाध्यायात् अधीते तर्हि अथवा गुरोः अधीते पंचमी विभक्तिः अत्र अस्ति अधीते सम्यक् पूर्वम् अध्ययनं करोति तदा भीतिः यस्मात् अस्ति यथा मकरः जलात् बहिः आगच्छति बहिः योगे अपि पंचमी अथवा अहं मकरात् बिभेमि बिभेमि भीतिः अस्ति बहिः अस्ति अथवा तत्र बहिः आरभ्य पूर्वं परम् आरात् ऋते अधीते रक्षति इत्यादीनाम् उपपदानां योगे पंचमी विभक्तिर्भवति कथम् इति भवति अत्र पदानि दत्तानि सन्ति भवन्तः अत्र द्रष्टुं शक्नुवन्ति इदानीम् अहं चिन्तयामि अयं कालः अस्ति अद्य यतोहि पूर्वमेव उक्तवान् आसम् अहं यत् अद्य सुभाषितक्रमः भविष्यति न भवन्तः सुभाषितानि श्रावयिष्यन्ति तर्हि अधुना भवतां सुभाषितकालः आरम्भः तर्हि सुभाषितं वयं शृणुमः